Namaste devotees. In this video, I have chanted a very rare and powerful Sri Parashurama mantra. This mantra is written by Sri Vasudevananda Saraswati. Lord Parashurama is an avatar of Lord Sri Vishnu. By listening to this powerful mantra for 108 times, protection will be obtained. All types of fears will be destroyed and also sins will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Parashuramaya Namaha. परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते। वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते। वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः। रम्यं भृगुकुलोत्तंस्तं घनश्यामं मनोहरम्।